विद्युभे त्वष्टुर्विद्यते विद्यते त्वष्टुस्त्रष्टुर्विद्यतिर्जायमानात् जायमानात् विद्यतस्त्रष्टुस्त्रष्टुर्विद्यतिर्जायमानात् विद्यतिर्जायमानात् जायमानात् विद्यतिर्जायमानात् प्रतीचि प्रतीचि जायमानात् विद्यतिर्जायमानात् प्रतीचि जायमानात् प्रतीचि प्रतीचि जायमानात् जायमानात् प्रतीचि सिंहं सिंहं प्रतीचि जायमानात् जायमानात् प्रतीचि सिंहं प्रतीचि सिंहं सिंहं प्रतीचि प्रतीचि सिंहं प्रति सिंहं प्रतीचि प्रतीचि सिंहं प्रति प्रतीचि इति प्रतीचि सिंहं प्रति सिंहं सिंहं प्रति जोषः अखिलांड कोटि ब्रह्मांड नायक ऋग्वेद प्रियान् ऋग्वेद सेवामवसारयान् ओम अग्निभिः प्रोहितं यज्ञस्य देवमृत्विजम् होतारं रत्नधातम् ओम आविष्ट्यो वर्धते वर्धत आविष्ट्य आविष्ट्यो वर्धते चारुश्चारुर्वर्धत शतं वर्षसहस्राणि दीक्षिता सप्तमासता कामेश्वरो वै श्रवणददातु कुबेराय वै श्रवणाय महाराजाय नमः केतुर्जन्मन्नकेतुरेवेशमर्या वेशसे समशक्तिर्जायथाः वायुश्वेतसिकदुर्गः संवत्सरो विशोवर्णैः नित्यास्ते विचरास्तव सुसुधर्ममण्डलं सुब्रह्म सदस्तं विचक्रमाणस्ते विष्णोरामस विष्णोः पृष्ठमस विष्णोश्चन्द्रेष्ठोरस विष्णोर्ध्रुवमस वैष्णवमस विष्णवे यो वेदादुष्करं प्राप्तो वेदान्ते च प्रतिष्ठितः तस्य प्रविलीनस्य यः परः स महेश्वरः समेत अनंतपद्मनाभस्वामिने महावेदोक्त मंत्रपुष्पाञ्जलिं समर्पयामि। दूरमात्मच्छत्रवोऽयं तथैताः तदनिलः